इदं सुरूपं तथा वा कलत्रं यशश्चारुचित्र धनं मेरुतुल्यम् मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम् आधारनिलयो धाता पुष्पहासः प्रजागरः ऊर्ध्वगस्तत्पथाचारः प्राणदः प्रणवः पणः आधारनिलयः इति आध्रियते अस्मिन् इत्याधारः आ इत्युपसर्गपूर्वक धृञ् धारणे इति धातोः घञ् प्रत्ययं कृत्वा आधारः इति शब्दः कर्तव्यः। एवमेव निलीयते अस्मिन् इति निलयः नि उपसर्गपूर्वक लीङ् धातोः एरच् प्रत्ययः निलयः। तथा च पृथिव्यादीनां पञ्चमहाभूतानाम् आधाराणामप्याधारत्वाद् आधारनिलयः इति। पृथिव्यादीनि पञ्चमहाभूतानि अन्येषां सर्वेषाम् आधारभूतानि भवन्ति। तेषामप्ययं भगवान् आधारभूतः सर्वाधिष्ठानम् इति कृत्वा आधारनिलयः आधाराणां निलयः आधारनिलयः इति शब्दः अयं योजनीयः। आधारनिलयाय नमः। अनन्तरं धाता इति धान्यधातोः तृच् प्रत्यये धाता इति रूपं सर्वस्य धारकः इत्यर्थः विधाता नियामकः इत्यर्थः अथवा संहारसमये सर्वाः प्रजाः धयति इति धाता इति वा धात्वन्तरादिदं रूपं भवति। धेट् पाने इति धातोः तृच् प्रत्ययं कृत्वापि इदं रूपं भवति धात्रे नमः इति। कदाचित् अधात्रे इत्यपि पदच्छेदं कुर्वन्ति, तदपि नञ्समासं कृत्वा योजयितुं शक्यते। परमार्थदृष्ट्या कस्यापि आधारो न भवति इत्यभिप्रायेण अधाता इत्यपि योजयितुं शक्यते। इतः परं पुष्पहासः इति शब्दः पुष्पविकसने इति धातोः अच् प्रत्यये पुष्पम् इति शब्दः। एवं हस धातुः हसनार्थकः हस धातुः पुष्प इव हासः यस्य सः पुष्पहासः इति। मुकुलात्मना स्थितानां पुष्पाणां हासः यथा मनोहरः भवति तद्वत् प्रपञ्चरूपेण विकासरूपः हासः भगवतः अतीव मनोहरो भवति इति कृत्वा पुष्पहासः इति भगवतः नाम। पुष्पहासाय नमः। प्रजागरः इति तदनन्तरं प्रकर्षेण जागरः इति। भक्तानां रक्षणार्थं सर्वदा जागरूकः भगवान् इति कृत्वा प्रजागरः। जागृनिद्राक्षये इति धातोः अच् प्रत्ययः प्रजागराय नमः। अनन्तरम् ऊर्ध्वगः सर्वेषां भूतानाम् उपरि तिष्ठति इत्यूर्ध्वगः ऊर्ध्वं गच्छति इत्यूर्ध्वगः। ऊर्ध्वम् इत्यस्य उपरि इत्यर्थः। गमधातोः डप्रत्ययान्तरूपमिदं भवति। ऊर्ध्वमाने इति धातोः ऊर्ध्वशब्दः निष्पादनीयः। ऊर्ध्वगाय नमः। तत्पथाचारः इति तदनन्तरं ततां पन्थानः मार्गाः तत्पथाः ततां कर्माणि इत्यर्थः। सन्तः सज्जनाः सज्जनानां यानि कर्माणि तानि कर्माणि सत्पथाः इत्युच्यते। तान् तत्पथान् आचरति इति सत्पथाचारः। लोकसंग्रहार्थं नानवाप्तमवाप्तव्यं वर्त एव च कर्मणि इति भगवता गीतायाम् उक्तं। यद्यपि मया प्राप्तव्यं किमपि नास्ति तथापि लोकसंग्रहाय अहं कर्ममार्गे अवतिष्ठमानः अस्मि इत्युक्तरीत्या भगवान् सत्पथाचारः इत्युच्यते। अतः सत्पथाचाराय नमः इति स्तूयते। एवं प्राणदः प्राणान् ददाति इति प्राणदः। धान्यधातोः कप्रत्ययः मृतान् जीवयति यद्यायुर्वर्तते तर्हि मरणोन्मुखान् उज्जीवयति नूतनाम् ऊर्जां ददाति इत्यभिप्रायेण प्राणदः इति। प्रणवः प्रकर्षेण नवः नु स्तुतौ इति धातुः प्र इत्युपसर्गः घ प्रत्ययः प्रणवः इति शब्दो भवति। णत्वं च भवति तदानीं प्रणवः इति लभ्यते। प्रणवस्तु भगवदुपासनस्य अतिप्रधानम् आलम्बनं भवति इति कृत्वा तदभेदोपचारेण भगवान् प्रणवः इति स्तूयते। प्रणवाय नमः।
ओङ्कारात्मकत्वात् भगवान् प्रणवः इति स्तूयते प्रणौति अनेन इति प्रणवः ओङ्कारः ओङ्कारेण भगवान् स्तूयते इति प्रणवाय नमः पणः इत्यन्तिमं नाम पणशब्दः पणव्यवहारे स्तुतौ च अर्थद्वये वर्तते व्यवहारः इत्यर्थे व्यवह्रियते पणेन व्यवह्रियते पणं दत्वा वस्तु अपेक्षितं वस्तु स्वीक्रियते अस्माभिः पणव्यवहारे इति धातुः एवं पणस्तुतौ इति धातुः सः धातुः अत्र अपेक्ष्यते अच् प्रत्ययः पणः इति शब्दो भवति व्यवहारार्थकं धातुं स्वीकृत्यापि पणते इति पणः इत्येवं व्यवहारसाधनं भगवन्तं विना भगवदनुग्रहं विना व्यवहारोऽपि न प्रवर्तते इति कृत्वा सर्वव्यवहार अनुग्राहकत्वात् भगवान् पणः इति अभेदोपचारेण कथ्यते पणशब्देन पुण्यकर्माणि लक्ष्यन्ते इत्यपि भवति पणसाध्यानि पुण्यकर्माणि लक्ष्यन्ते तैः कर्मभिः प्राप्तव्यः भगवान् इति पणः इति स्तूयते इत्येवम् अनेकथा अस्य व्याख्यानं सम्भवति